પાણી એક ગ્લાસ તો એમાં છે ને લોટો છે ઓમ સ્વસ્તિ ના ઇન્દ્રો રુદ્રશવા स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु गङ्गेस्य वैमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं गुरुब्रह्माण्डो तीर्थानि पुष्टानां तीर्थं देहि दिवाकरः सर्वसमाधिके सौम्ये लोकलज्जनिवारणये पयो ददामि देवर्षं स्नानार्थं प्रतिगृह्यतां त्रिक्षरष्टमहाकाये कल्पान्ते दनोपमं भैरवाय नमस्तुभ्यं ज्ञातामर्जितं देवराजस्य व्यमानपावनादिपङ्कजं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे। वाह बटुआ। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्मा तस्मै श्री गुरुवे नमः। त्वमेव माता च पिता त्वमेव बन्धु च सखा त्वमेव विद्या द्रविणां त्वमेव सर्वं मम देव कायेन वाचा मनसेति समर्पयामि। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनो हरि।